सारं हृदयेन्द्रहारं सदा वसन्तं हृदयारविन्दे त्वं भवामि सहितं नमामि नृतांगण चरण डोळ्यांनी पाहिन रूप तुझे प्रेमे आलिंगीन आनंदे पूजिन भावे ओवाळीन म्हणे नमा त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्र। આજ રોજ વરસાદને તળાવો ઓગની જવાથી મેઘલાડવા બનાવ્યા છે અને બધા કચ્છવાળા અને બહારવાળા ભાઈઓ બેસીને સાથે કાલે ખાવા જમવાના છીએ. જમવાના કહેવાય